श्रीलक्ष्मीकवचम् ईश्वर उवाच अथ वक्षे महेशानि कवचं सर्वकामदं यस्य विज्ञानमात्रेण भवेत् साक्षात् सदाशिवः नार्चनं तस्य देवेशे मन्त्रमात्रं जपेन्नरः स भवेत् पार्वतीपुत्रः सर्वशास्त्रेषु पारगः विद्यार्थिना सदा सेव्या विशेषे विष्णुवल्लभा विनियोगः अस्याश्चतुरक्षरि विष्णुवनितारूपायाः कवचस्य श्रीभगवान् शिवऋषिरनुष्टुप् छन्दो वाग्भवी देवता वाग्भवं बीजं लज्जाशक्तिरमाकीलकं कामबीजात्मकं कवचं मम सुपाण्डित्य कवित्व सर्वसिद्धिसमृद्धे जपे विनियोगः ऐङ्कारे मस्तके पातु वाग्भवी सर्वसिद्धिदा ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च साङ्करे जिह्वायां मुखवृत्ते च कर्णयोर्गण्डयोर्नसि ओधाष्ठरे दन्तपङ्क्तौ तालुमूले हनौ पुनः पातु मां विष्णुवनिता लक्ष्मीः श्रीवर्णरूपिणी कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वती हृदये मणिबन्धे च ग्रीवायां पार्श्वयोः पुनः सर्वाङ्गे पातु कामेशे महादेवी समुन्नतिः व्युष्टिः पातु महामाया उत्कृष्टिः सर्वदावतु सन्धिं पातु सदा देवी सर्वत्र शम्भुवल्लभा वाग्भवी सर्वदा पातु पातु मां हरिगेहिनी रमा पातु सदा देवी पातु माया स्वराट् स्वयं सर्वाङ्गे पातु मां लक्ष्मीर्विष्णुमाया सुरेश्वरी विजया पातु भवने जाया पातु सदा मम शिवदूते सदा पातु सुन्दरी पातु सर्वदा भैरवी पातु सर्वत्र भैरुण्डा सर्वदावतु त्वरिता पातु मां नित्यम् उग्रतारा सदावतु पातु मां कालिका नित्यं कालरात्रिः सदावतु नवदुर्गा सदा पातु कामाख्या सर्वदावतु योगिन्यः सर्वदा पातु मुद्राः पातु सदा मम मातरः पातु देव्यश्च चक्रस्था योगिनी गणाः सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा पातु मां देवदेवी च लक्ष्मीः सर्वसमृद्धिदा इति ते कथितं दिव्यं कवचं सर्वसिद्धये यत्र तत्र न वक्तव्यं यदीच्छेदात्मनो हितं सठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनाङ्गे अतिरिक्ताङ्गे दर्शयेन्न कदाचन नैस्तवं दर्शयेत् दिव्यं सन्दर्श्य शिवः भवेत् कुलीनाय महोक्षराय दुर्गा भक्तिपराय च वैष्णवाय विशुद्धाय दद्यात् कवचमुत्तमं निजशिष्याय शान्ताय धनिने ज्ञानिने तथा दद्यात् कवचमित्युक्तं सर्वतन्त्रसमन्वितं विलिख्य कवचं दिव्यं स्वयंभुकुसुमैः शुभैः स्वशुक्रैः परशुक्रैश्च नानागन्धसमन्वितैः गोरोचनाकुङ्कुमेन रक्तचन्दकेन वा सुतिथौ शुभयोगे वा श्रवणायां रवेर्दिने अश्विन्यां कृत्तिकायां वा फल्गुन्यां वा मघासु च पूर्वभाद्रपदायोगे स्वात्यां मङ्गलवासरे विलिखेत् प्रपठेत् स्तोत्रं शुभयोगे सुरालये आयुष्मत्प्रीतियोगे च ब्रह्मयोगे विशेषतः इन्द्रयोगे शुभयोगे शुक्रयोगे तथैव च कौलवे बालवे चैव वणिजे नैव सत्तमः शून्यागारे श्मशाने वा विजने च विशेषतः कुमारीं पूजयित्वादौ यजेद्देवीं सनातनीं मत्स्यमांसैः शाकशूपः पूजयेत् परदेवतां घृताद्यैः सोपकरणैः पूपसूपैर्विशेषतः ब्राह्मणान् भोजयित्वादौ प्रीणयेत् परमेश्वरीं बहुना किमिहोक्तेन कृते त्वेवं दिनत्रयं तदाधरेन्महारक्षां शङ्करेणाभिभासितं मारणद्वेषणादीनि लभते नात्र संशयः स भवेत् पार्वतीपुत्रः सर्वशास्त्रविशारदः गुरुर्देवो हरः साक्षात् पत्नी तस्य हरप्रिया अभेदेन भजेद्यस्तु
तस्य सिद्धिरदूरतः। सर्वदेवमयीं देवीं सर्वमन्त्रमयीं तथा सुभक्त्या पूजयेद्यस्तु स भवेत् कमलाप्रियः। रक्तपुष्पैस्तथा गन्धैर्वस्त्रालङ्करणैस्तथा भक्त्या यः पूजयेद्देवीं लभते परमां गतिं। नारी वा पुरुषो वापि यः पठेत् कवचं शुभं मन्त्रसिद्धिः कार्यसिद्धिर्लभते नात्र संशयः। पठति य इह मर्त्यो नित्यमार्द्रान्तरात्मा जपफलमनुमेयं लप्स्यते यद्विधेयं स भवति पदमुच्चैः सम्पदां पादनम्रः। क्षितिपमुकुटलक्ष्मीर्लक्षणानां चिराय। ईश्वर उवाच अथ वक्षे महेशानि कवचं सर्वकामदं यस्य विज्ञानमात्रेण भवेत् साक्षात् सदाशिवः। नार्चनं तस्य देवेशे मन्त्रमात्रं जपेन्नरः स भवेत् पार्वतीपुत्रः सर्वशास्त्रेषु पारगः। विद्यार्थिना सदा सेव्या विशेषे विष्णुवल्लभा। विनियोगः अस्याश्चतुरक्षरि विष्णुवनितारूपायाः कवचस्य श्रीभगवान् शिवऋषिरनुष्टुप् छन्दो वाग्भवी देवता। वाग्भवं बीजं लज्जाशक्तिरमाकीलकं कामबीजात्मकं कवचं मम सुपाण्डित्य कवित्व सर्वसिद्धिसमृद्धे जपे विनियोगः। ऐङ्कारे मस्तके पातु वाग्भवी सर्वसिद्धिदा। ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च साङ्करे। जिह्वायां मुखवृत्ते च कर्णयोर्गण्डयोर्नसि। ओधाष्ठरे दन्तपङ्क्तौ तालुमूले हनौ पुनः। पातु मां विष्णुवनिता लक्ष्मीः श्रीवर्णरूपिणी। कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वती। हृदये मणिबन्धे च ग्रीवायां पार्श्वयोः पुनः। सर्वाङ्गे पातु कामेशे महादेवी समुन्नतिः। व्युष्टिः पातु महामाया उत्कृष्टिः सर्वदावतु। सन्धिं पातु सदा देवी सर्वत्र शम्भुवल्लभा। वाग्भवी सर्वदा पातु पातु मां हरिगेहिनी। रमा पातु सदा देवी पातु माया स्वराट् स्वयं। सर्वाङ्गे पातु मां लक्ष्मीर्विष्णुमाया सुरेश्वरी। विजया पातु भवने जाया पातु सदा मम। शिवदूते सदा पातु सुन्दरी पातु सर्वदा। भैरवी पातु सर्वत्र भैरुण्डा सर्वदावतु। त्वरिता पातु मां नित्यम् उग्रतारा सदावतु। पातु मां कालिका नित्यं कालरात्रिः सदावतु। नवदुर्गा सदा पातु कामाख्या सर्वदावतु। योगिन्यः सर्वदा पातु मुद्राः पातु सदा मम। मातरः पातु देव्यश्च चक्रस्था योगिनी गणाः। सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा। पातु मां देवदेवी च लक्ष्मीः सर्वसमृद्धिदा। इति ते कथितं दिव्यं कवचं सर्वसिद्धये। यत्र तत्र न वक्तव्यं यदीक्षेदात्मनो हितं। सठाय भक्तिहीनाय निन्दकाय महेश्वरी। न्यूनाङ्गे अतिरिक्ताङ्गे दर्शयेन्न कदाचन। नैस्तवं दर्शयेद् दिव्यं सन्दर्श्य शिवः भवेत्। कुलीनाय महोक्षराय दुर्गा भक्तिपराय च। वैष्णवाय विशुद्धाय दद्यात् कवचमुत्तमं। निजशिष्याय शान्ताय धनिने ज्ञानिने तथा दद्यात् कवचमित्युक्तं सर्वतन्त्रसमन्वितं। विलिख्य कवचं दिव्यं स्वयंभुकुसुमैः शुभैः स्वशुक्रैः परशुक्रैश्च नानागन्धसमन्वितैः। गोरोचनाकुङ्कुमेन रक्तचन्दकेन वा सुतिथौ शुभयोगे वा श्रवणायां रवेर्दिने। अश्विन्यां कृत्तिकायां वा फल्गुन्यां वा मघासु च। पूर्वभाद्रपदायोगे स्वात्यां मङ्गलवासरे। विलिखेत् प्रपठेत् स्तोत्रं शुभयोगे सुरालये। आयुष्मत्प्रीतियोगे च ब्रह्मयोगे विशेषतः। इन्द्रयोगे शुभयोगे शुक्रयोगे तथैव च। कौलवे बालवे चैव वणिजे नैव सत्तमः।
शून्यागारे श्मशाने वा विजने च विशेषतः कुमारीं पूजयित्वादौ यजेद्देवीं सनातनीं मत्स्यमांसैः शाकशूपः पूजयेत् परदेवतां घृताद्यैः सोपकरणैः पूपसूपैर्विशेषतः ब्राह्मणान् भोजयित्वादौ प्रीणयेत् परमेश्वरीं बहुना किमिहोक्तेन कृते त्वेवं दिनत्रयं तदाधरेन्महारक्षां शङ्करेणाभिभासितं मारणद्वेषणादीनि लभते नात्र संशयः स भवेत् पार्वतीपुत्रः सर्वशास्त्रविशारदः गुरुर्देवो हरः साक्षात् पत्नी तस्य हरप्रिया अभेदेन भजेद्यस्तु तस्य सिद्धिरदूरतः सर्वदेवमयीं देवीं सर्वमन्त्रमयीं तथा सुभक्त्या पूजयेद्यस्तु स भवेत् कमलाप्रियः रक्तपुष्पैस्तथा गन्धैर्वस्त्रालङ्करणैस्तथा भक्त्या यः पूजयेद्देवीं लभते परमां गतिं नारी वा पुरुषो वापि यः पठेत् कवचं शुभं मन्त्रसिद्धिः कार्यसिद्धिर्लभते नात्र संशयः पठति य इह मर्त्यो नित्यमार्द्रान्तरात्मा जपफलमनुमेयं लप्स्यते यद्विधेयं स भवति पदमुच्चैः सम्पदां पादनम्रः क्षितिपमुकुटलक्ष्मीर्लक्षणानां चिराय ईश्वर उवाच अथ वक्षे महेशानि कवचं सर्वकामदं यस्य विज्ञानमात्रेण भवेत् साक्षात् सदाशिवः नार्चनं तस्य देवेशे मन्त्रमात्रं जपेन्नरः स भवेत् पार्वतीपुत्रः सर्वशास्त्रेषु पारगः विद्यार्थिना सदा सेव्या विशेषे विष्णुवल्लभा विनियोगः अस्याश्चतुरक्षरि विष्णुवनितारूपायाः कवचस्य श्रीभगवान् शिवऋषिरनुष्टुप् छन्दो वाग्भवी देवता वाग्भवं बीजं लज्जाशक्तिरमाकीलकं कामबीजात्मकं कवचं मम सुपाण्डित्य कवित्व सर्वसिद्धिसमृद्धे जपे विनियोगः ऐङ्कारे मस्तके पातु वाग्भवी सर्वसिद्धिदा ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च शाङ्करे जिह्वायां मुखवृत्ते च कर्णयोर्गण्डयोर्नसि ओधाष्ठरे दन्तपङ्क्तौ तालुमूले हनौ पुनः पातु मां विष्णुवनिता लक्ष्मीः श्रीवर्णरूपिणी कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वती हृदये मणिबन्धे च ग्रीवायां पार्श्वयोः पुनः सर्वाङ्गे पातु कामेशे महादेवी समुन्नतिः व्युष्टिः पातु महामाया उत्कृष्टिः सर्वदावतु सन्धिं पातु सदा देवी सर्वत्र शम्भुवल्लभा वाग्भवी सर्वदा पातु पातु मां हरिगेहिनी रमा पातु सदा देवी पातु माया स्वराट् स्वयं सर्वाङ्गे पातु मां लक्ष्मीर्विष्णुमाया सुरेश्वरी विजया पातु भवने जाया पातु सदा मम शिवदूते सदा पातु सुन्दरी पातु सर्वदा भैरवी पातु सर्वत्र भैरुण्डा सर्वदावतु त्वरिता पातु मां नित्यम् उग्रतारा सदावतु पातु मां कालिका नित्यं कालरात्रिः सदावतु नवदुर्गा सदा पातु कामाख्या सर्वदावतु योगिन्यः सर्वदा पातु मुद्राः पातु सदा मम मातरः पातु देव्यश्च चक्रस्था योगिनी गणाः सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा पातु मां देवदेवी च लक्ष्मीः सर्वसमृद्धिदा इति ते कथितं दिव्यं कवचं सर्वसिद्धये यत्र तत्र न वक्तव्यं यदीच्छेदात्मनो हितं सठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनाङ्गे अतिरिक्ताङ्गे दर्शयेन्न कदाचन नैस्तवं दर्शयेत् दिव्यं सन्दर्श्य शिवः भवेत् कुलीनाय महोक्षराय दुर्गा भक्तिपराय च वैष्णवाय विशुद्धाय दद्यात् कवचमुत्तमं निजशिष्याय शान्ताय धनिने ज्ञानिने तथा
दद्यात् कवचमित्युक्तं सर्वतन्त्रसमन्वितं विलिख्य कवचं दिव्यं स्वयंभुकुसुमैः शुभैः स्वशुक्रैः परशुक्रैश्च नानागन्धसमन्वितैः गोरोचनाकुङ्कुमेन रक्तचन्दकेन वा सुतिथौ शुभयोगे वा श्रवणायां रवेर्दिने अश्विन्यां कृत्तिकायां वा फल्गुन्यां वा मघासु च पूर्वभाद्रपदायोगे स्वात्यां मङ्गलवासरे विलिखेत् प्रपठेत् स्तोत्रं शुभयोगे सुरालये आयुष्मत्प्रीतियोगे च ब्रह्मयोगे विशेषतः इन्द्रयोगे शुभयोगे शुक्रयोगे तथैव च कौलवे बालवे चैव वणिजेनैव सत्तमः शून्यागारे श्मशाने वा विजने च विशेषतः कुमारीं पूजयित्वादौ यजेद्देवीं सनातनीं मत्स्यमांसैः शाकशूपः पूजयेत्परदेवतां घृताद्यैः सोपकरणैः पूपसूपैर्विशेषतः ब्राह्मणान् भोजयित्वादौ प्रीणयेत्परमेश्वरीं बहुना किमिहोक्तेन कृते त्वेवं दिनत्रयं तदा धरेन्महारक्षां शङ्करेणाभिभासितं मारणद्वेषणादीनि लभते नात्र संशयः स भवेत्पार्वतीपुत्रः सर्वशास्त्रविशारदः गुरुर्देवो हरः साक्षात् पत्नी तस्य हरप्रिया अभेदेन भजेद्यस्तु तस्य सिद्धिरदूरतः सर्वदेवमयीं देवीं सर्वमन्त्रमयीं तथा सुभक्त्या पूजयेद्यस्तु स भवेत्कमलाप्रियः रक्तपुष्पैस्तथा गन्धैर्वस्त्रालङ्करणैस्तथा भक्त्या यः पूजयेद्देवीं लभते परमां गतिं नारी वा पुरुषो वापि यः पठेत् कवचं शुभं मन्त्रसिद्धिः कार्यसिद्धिर्लभते नात्र संशयः पठति य इह मर्त्यो नित्यमार्द्रान्तरात्मा जपफलमनुमेयं लप्स्यते यद्विधेयं स भवति पदमुच्चैः सम्पदां पादनम्रः क्षितिपमुकुटलक्ष्मीर्लक्षणानां चिराय ईश्वर उवाच अथ वक्षे महेशानि कवचं सर्वकामदं यस्य विज्ञानमात्रेण भवेत् साक्षात् सदाशिवः नार्चनं तस्य देवेशे मन्त्रमात्रं जपेन्नरः स भवेत् पार्वतीपुत्रः सर्वशास्त्रेषु पारगः विद्यार्थिना सदा सेव्या विशेषे विष्णुवल्लभा विनियोगः अस्याश्चतुरक्षरि विष्णुवनितारूपायाः कवचस्य श्रीभगवान् शिवऋषिरनुष्टुप् छन्दो वाग्भवी देवता वाग्भवं बीजं लज्जाशक्तिरमाकीलकं कामबीजात्मकं कवचं मम सुपाण्डित्य कवित्व सर्वसिद्धिसमृद्धे जपे विनियोगः ऐङ्कारे मस्तके पातु वाग्भवी सर्वसिद्धिदा ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च साङ्करे जिह्वायां मुखवृत्ते च कर्णयोर्गण्डयोर्नसि ओधाष्ठरे दन्तपङ्क्तौ तालुमूले हनौ पुनः पातु मां विष्णुवनिता लक्ष्मीः श्रीवर्णरूपिणी कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वती हृदये मणिबन्धे च ग्रीवायां पार्श्वयोः पुनः सर्वाङ्गे पातु कामेशे महादेवी समुन्नतिः व्युष्टिः पातु महामाया उत्कृष्टिः सर्वदावतु सन्धिं पातु सदा देवी सर्वत्र शम्भुवल्लभा वाग्भवी सर्वदा पातु पातु मां हरिगेहिनी रमा पातु सदा देवी पातु माया स्वराट् स्वयं सर्वाङ्गे पातु मां लक्ष्मीर्विष्णुमाया सुरेश्वरी विजया पातु भवने जाया पातु सदा मम शिवदूते सदा पातु सुन्दरी पातु सर्वदा भैरवी पातु सर्वत्र भैरूण्डा सर्वदावतु त्वरिता पातु मां नित्यम् उग्रतारा सदावतु पातु मां कालिका नित्यं कालरात्रिः सदावतु नवदुर्गा सदा पातु कामाख्या सर्वदावतु योगिन्यः सर्वदा पातु मुद्राः पातु सदा मम
मातरः पातु देव्यश्च चक्रस्था योगिनीगणाः सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा पातु मां देवदेवी च लक्ष्मीः सर्वसमृद्धिदा इति ते कथितं दिव्यं कवचं सर्वसिद्धये यत्र तत्र न वक्तव्यं यदीच्छेदात्मनो हितं सठाय भक्तिहीनाय निन्दकाय महेश्वरे न्यूनाङ्गे अतिरिक्ताङ्गे दर्शयेन्न कदाचन नैस्तवं दर्शयेद् दिव्यं सन्दर्श्य शिवः भवेत् कुलीनाय महोक्षराय दुर्गा भक्तिपराय च वैष्णवाय विशुद्धाय दद्यात् कवचमुत्तमं निजशिष्याय शान्ताय धनिने ज्ञानिने तथा दद्यात् कवचमित्युक्तं सर्वतन्त्रसमन्वितं विलिख्य कवचं दिव्यं स्वयंभुकुसुमैः शुभैः स्वशुक्रैः परशुक्रैश्च नानागन्धसमन्वितैः गोरोचनाकुङ्कुमेन रक्तचन्दकेन वा सुतिथौ शुभयोगे वा श्रवणायां रवेर्दिने अश्विन्यां कृत्तिकायां वा फल्गुन्यां वा मघासु च पूर्वभाद्रपदायोगे स्वात्यां मङ्गलवासरे विलिखेत् प्रपठेत् स्तोत्रं शुभयोगे सुरालये आयुष्मत्प्रीतियोगे च ब्रह्मयोगे विशेषतः इन्द्रयोगे शुभयोगे शुक्रयोगे तथैव च कौलवे बालवे चैव वणिजे नैव सत्तमः शून्यागारे श्मशाने वा विजने च विशेषतः कुमारीं पूजयित्वादौ यजेद्देवीं सनातनीं मत्स्यमांसैः शाकशूपः पूजयेत् परदेवतां घृताद्यैः सोपकरणैः पूपसूपैर्विशेषतः ब्राह्मणान् भोजयित्वादौ प्रीणयेत् परमेश्वरीं बहुना किमिहोक्तेन कृते त्वेवं दिनत्रयं तदा धरेन्महारक्षां शङ्करेणाभिभासितं मारणद्वेषणादीनि लभते नात्र संशयः स भवेत् पार्वतीपुत्रः सर्वशास्त्रविशारदः गुरुर्देवो हरः साक्षात् पत्नी तस्य हरप्रिया अभेदेन भजेद्यस्तु तस्य सिद्धिरदूरतः सर्वदेवमयीं देवीं सर्वमन्त्रमयीं तथा सुभक्त्या पूजयेद्यस्तु स भवेत् कमलाप्रियः रक्तपुष्पैस्तथा गन्धैर्वस्त्रालङ्करणैस्तथा भक्त्या यः पूजयेद्देवीं लभते परमां गतिं नारी वा पुरुषो वापि यः पठेत् कवचं शुभं मन्त्रसिद्धिः कार्यसिद्धिर्लभते नात्र संशयः पठति य इह मर्त्यो नित्यमार्द्रान्तरात्मा जपफलमनुमेयं लप्स्यते यद्विधेयं स भवति पदमुच्चैः सम्पदां पादनम्रः क्षितिपमुकुटलक्ष्मीर्लक्षणानां चिराय ईश्वर उवाच अथ वक्षे महेशानि कवचं सर्वकामदं यस्य विज्ञानमात्रेण भवेत् साक्षात् सदाशिवः नार्चनं तस्य देवेशे मन्त्रमात्रं जपेन्नरः स भवेत् पार्वतीपुत्रः सर्वशास्त्रेषु पारगः विद्यार्थिना सदा सेव्या विशेषे विष्णुवल्लभा विनियोगः अस्याश्चतुरक्षरि विष्णुवनितारूपायाः कवचस्य श्रीभगवान् शिवऋषिरनुष्टुप् छन्दो वाग्भवी देवता वाग्भवं बीजं लज्जाशक्तिरमाकीलकं कामबीजात्मकं कवचं मम सुपाण्डित्य कवित्व सर्वसिद्धिसमृद्धे जपे विनियोगः ऐङ्कारे मस्तके पातु वाग्भवी सर्वसिद्धिदा ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च साङ्करे जिह्वायां मुखवृत्ते च कर्णयोर्गण्डयोर्नसि ओधाष्ठरे दन्तपङ्क्तौ तालुमूले हनौ पुनः पातु मां विष्णुवनिता लक्ष्मीः श्रीवर्णरूपिणी कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वती हृदये मणिबन्धे च ग्रीवायां पार्श्वयोः पुनः सर्वाङ्गे पातु कामेशे महादेवी समुन्नतिः व्युष्टिः पातु महामाया उत्कृष्टिः सर्वदावतु
सन्धिं पातु सदा देवी सर्वत्र शम्भुवल्लभा वाग्भवी सर्वदा पातु पातु मां हरिगेहिनी रमा पातु सदा देवी पातु मायास्वराट् स्वयं सर्वाङ्गे पातु मां लक्ष्मीर्विष्णुमाया सुरेश्वरी विजया पातु भवने जाया पातु सदा मम शिवदूते सदा पातु सुन्दरी पातु सर्वदा भैरवी पातु सर्वत्र भैरुण्डा सर्वदावतु त्वरिता पातु मां नित्यम् उग्रतारा सदावतु पातु मां कालिका नित्यं कालरात्रिः सदावतु नवदुर्गा सदा पातु कामाख्या सर्वदावतु योगिन्यः सर्वदा पातु मुद्राः पातु सदा मम मातरः पातु देव्यश्च चक्रस्था योगिनी गणाः सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा पातु मां देवदेवी च लक्ष्मीः सर्वसमृद्धिदा इति ते कथितं दिव्यं कवचं सर्वसिद्धये यत्र तत्र न वक्तव्यं यदीक्षेदात्मनो हितं सठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनाङ्गे अतिरिक्ताङ्गे दर्शयेन्न कदाचन नैस्तवं दर्शयेद् दिव्यं सन्दर्श्य शिवः भवेत् कुलीनाय महोक्षराय दुर्गा भक्तिपराय च वैष्णवाय विशुद्धाय दद्यात् कवचमुत्तमं निजशिष्याय शान्ताय धनिने ज्ञानिने तथा दद्यात् कवचमित्युक्तं सर्वतन्त्रसमन्वितं विलिख्य कवचं दिव्यं स्वयंभुकुसुमैः शुभैः स्वशुक्रैः परशुक्रैश्च नानागन्धसमन्वितैः गोरोचनाकुङ्कुमेन रक्तचन्दकेन वा सुतिथौ शुभयोगे वा श्रवणायां रवेर्दिने अश्विन्यां कृत्तिकायां वा फल्गुन्यां वा मघासु च पूर्वभाद्रपदायोगे स्वात्यां मङ्गलवासरे विलिखेत् प्रपठेत् स्तोत्रं शुभयोगे सुरालये आयुष्मत्प्रीतियोगे च ब्रह्मयोगे विशेषतः इन्द्रयोगे शुभयोगे शुक्रयोगे तथैव च कौलवे बालवे चैव वणिजेनैव सत्तमः शून्यागारे श्मशाने वा विजने च विशेषतः कुमारीं पूजयित्वादौ यजेद्देवीं सनातनीं मत्स्यमांसैः शाकशूपः पूजयेत् परदेवतां घृताद्यैः सोपकरणैः पूपसूपैर्विशेषतः ब्राह्मणान् भोजयित्वादौ प्रीणयेत् परमेश्वरीं बहुना किमिहोक्तेन कृते त्वेवं दिनत्रयं तदा धरेन्महारक्षां शङ्करेणाभिभासितं मारणद्वेषणादीनि लभते नात्र संशयः स भवेत् पार्वतीपुत्रः सर्वशास्त्रविशारदः गुरुर्देवो हरः साक्षात् पत्नी तस्य हरप्रिया अभेदेन भजेद्यस्तु तस्य सिद्धिरदूरतः सर्वदेवमयीं देवीं सर्वमन्त्रमयीं तथा सुभक्त्या पूजयेद्यस्तु स भवेत् कमलाप्रियः रक्तपुष्पैस्तथा गन्धैर्वस्त्रालङ्करणैस्तथा भक्त्या यः पूजयेद्देवीं लभते परमां गतिं नारी वा पुरुषो वापि यः पठेत् कवचं शुभं मन्त्रसिद्धिः कार्यसिद्धिर्लभते नात्र संशयः पठति य इह मर्त्यो नित्यमार्द्रान्तरात्मा जपफलमनुमेयं लप्स्यते यद्विधेयं स भवति पदमुच्चैः सम्पदां पादनम्रः क्षितिपमुकुटलक्ष्मीर्लक्षणानां चिराय ईश्वर उवाच अथ वक्षे महेशानि कवचं सर्वकामदं यस्य विज्ञानमात्रेण भवेत् साक्षात् सदाशिवः नार्चनं तस्य देवेशे मन्त्रमात्रं जपेन्नरः स भवेत् पार्वतीपुत्रः सर्वशास्त्रेषु पारगः विद्यार्थिना सदा सेव्या विशेषे विष्णुवल्लभा विनियोगः अस्याश्चतुरक्षरि विष्णुवनितारूपायाः कवचस्य श्रीभगवान् शिवऋषिरनुष्टुप् छन्दो वाग्भवी देवता वाग्भवं बीजं लज्जाशक्तिरमाकीलकं कामबीजात्मकं कवचं
मम सुपाण्डित्य कवित्व सर्वसिद्धिसमृद्धे जपे विनियोगः। ऐङ्कारे मस्तके पातु वाग्भवे सर्वसिद्धिदा। ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च साङ्करे। जिह्वायां मुखवृत्ते च कर्णयोर्गण्डयोर्नसि। ओधाष्ठरे दन्तपङ्क्तौ तालुमूले हनौ पुनः। पातु मां विष्णुवनिता लक्ष्मीः श्रीवर्णरूपिणी। कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वती। हृदये मणिबन्धे च ग्रीवायां पार्श्वयोः पुनः। सर्वाङ्गे पातु कामेशे महादेवी समुन्नतिः। व्युष्टिः पातु महामाया उत्कृष्टिः सर्वदावतु। सन्धिं पातु सदा देवी सर्वत्र शम्भुवल्लभा। वाग्भवी सर्वदा पातु पातु मां हरिगेहिनी। रमा पातु सदा देवी पातु माया स्वराट् स्वयं। सर्वाङ्गे पातु मां लक्ष्मीर्विष्णुमाया सुरेश्वरी। विजया पातु भवने जाया पातु सदा मम। शिवदूते सदा पातु सुन्दरी पातु सर्वदा। भैरवी पातु सर्वत्र भैरुण्डा सर्वदावतु। त्वरिता पातु मां नित्यम् उग्रतारा सदावतु। पातु मां कालिका नित्यं कालरात्रिः सदावतु। नवदुर्गा सदा पातु कामाख्या सर्वदावतु। योगिन्यः सर्वदा पातु मुद्राः पातु सदा मम। मातरः पातु देव्यश्च चक्रस्था योगिनी गणाः। सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा। पातु मां देवदेवी च लक्ष्मीः सर्वसमृद्धिदा। इति ते कथितं दिव्यं कवचं सर्वसिद्धये। यत्र तत्र न वक्तव्यं यदीच्छेदात्मनो हितं। सठाय भक्तिहीनाय निन्दकाय महेश्वरी। न्यूनाङ्गे अतिरिक्ताङ्गे दर्शयेन्न कदाचन। नैस्तवं दर्शयेद् दिव्यं सन्दर्श्य शिवः भवेत्। कुलीनाय महोक्षराय दुर्गा भक्तिपराय च। वैष्णवाय विशुद्धाय दद्यात् कवचमुत्तमं। निजशिष्याय शान्ताय धनिने ज्ञानिने तथा। दद्यात् कवचमित्युक्तं सर्वतन्त्रसमन्वितं। विलिख्य कवचं दिव्यं स्वयंभुकुसुमैः शुभैः। स्वशुक्रैः परशुक्रैश्च नानागन्धसमन्वितैः। गोरोचना कुङ्कुमेन रक्तचन्दकेन वा। सुतिथौ शुभयोगे वा श्रवणायां रवेर्दिने। अश्विन्यां कृत्तिकायां वा फल्गुन्यां वा मघासु च। पूर्वभाद्रपदायोगे स्वात्यां मङ्गलवासरे। विलिखेत् प्रपठेत् स्तोत्रं शुभयोगे सुरालये। आयुष्मत्प्रीतियोगे च ब्रह्मयोगे विशेषतः। इन्द्रयोगे शुभयोगे शुक्रयोगे तथैव च। कौलवे बालवे चैव वणिजे नैव सत्तमः। शून्यागारे श्मशाने वा विजने च विशेषतः। कुमारीं पूजयित्वादौ यजेद्देवीं सनातनीं। मत्स्यमांसैः शाकशूपः पूजयेत् परदेवतां। घृताद्यैः सोपकरणैः पूपसूपैर्विशेषतः। ब्राह्मणान् भोजयित्वादौ प्रीणयेत् परमेश्वरीं। बहुना किमिहोक्तेन कृते त्वेवं दिनत्रयं। तदा धरेन्महारक्षां शङ्करेणाभिभासितं। मारणद्वेषणादीनि लभते नात्र संशयः। स भवेत् पार्वतीपुत्रः सर्वशास्त्रविशारदः। गुरुर्देवो हरः साक्षात् पत्नी तस्य हरप्रिया। अभेदेन भजेद्यस्तु तस्य सिद्धिरदूरतः। सर्वदेवमयीं देवीं सर्वमन्त्रमयीं तथा। सुभक्त्या पूजयेद्यस्तु स भवेत् कमलाप्रियः। रक्तपुष्पैस्तथा गन्धैर्वस्त्रालङ्करणैस्तथा। भक्त्या यः पूजयेद्देवीं लभते परमां गतिं। नारी वा पुरुषो वापि यः पठेत् कवचं शुभं। मन्त्रसिद्धिः कार्यसिद्धिर्लभते नात्र संशयः। पठति य इह मर्त्यो नित्यमार्द्रान्तरात्मा। जपफलमनुमेयं लप्स्यते यद्विधेयं। स भवति पदमुच्चैः सम्पदां पादनम्रः।
क्षितिपमुकुटलक्ष्मीर्लक्षणानां चिराय। ईश्वर उवाच अथ वक्षे महेशानि कवचं सर्वकामदं यस्य विज्ञानमात्रेण भवेत् साक्षात् सदाशिवः। नार्चनं तस्य देवेशे मन्त्रमात्रं जपेन्नरः स भवेत् पार्वतीपुत्रः सर्वशास्त्रेषु पारगः। विद्यार्थिना सदा सेव्या विशेषे विष्णुवल्लभा। विनियोगः अस्याश्चतुरक्षरि विष्णुवनितारूपायाः कवचस्य श्रीभगवान् शिवऋषिरनुष्टुप् छन्दो वाग्भवी देवता। वाग्भवं बीजं लज्जाशक्तिरमाकीलकं कामबीजात्मकं कवचं मम सुपाण्डित्य कवित्व सर्वसिद्धिसमृद्धे जपे विनियोगः। ऐङ्कारे मस्तके पातु वाग्भवी सर्वसिद्धिदा। ह्रीं पातु चक्षुषोर्मध्ये चक्षुर्युग्मे च साङ्करे। जिह्वायां मुखवृत्ते च कर्णयोर्गण्डयोर्नसि। ओधाष्ठरे दन्तपङ्क्तौ तालुमूले हनौ पुनः। पातु मां विष्णुवनिता लक्ष्मीः श्रीवर्णरूपिणी। कर्णयुग्मे भुजद्वन्द्वे स्तनद्वन्द्वे च पार्वती। हृदये मणिबन्धे च ग्रीवायां पार्श्वयोः पुनः। सर्वाङ्गे पातु कामेशे महादेवी समुन्नतिः। व्युष्टिः पातु महामाया उत्कृष्टिः सर्वदावतु। सन्धिं पातु सदा देवी सर्वत्र शम्भुवल्लभा। वाग्भवी सर्वदा पातु पातु मां हरिगेहिनी। रमा पातु सदा देवी पातु माया स्वराट् स्वयं। सर्वाङ्गे पातु मां लक्ष्मीर्विष्णुमाया सुरेश्वरी। विजया पातु भवने जाया पातु सदा मम। शिवदूते सदा पातु सुन्दरी पातु सर्वदा। भैरवी पातु सर्वत्र भैरुण्डा सर्वदावतु। त्वरिता पातु मां नित्यम् उग्रतारा सदावतु। पातु मां कालिका नित्यं कालरात्रिः सदावतु। नवदुर्गा सदा पातु कामाख्या सर्वदावतु। योगिन्यः सर्वदा पातु मुद्राः पातु सदा मम। मातरः पातु देव्यश्च चक्रस्था योगिनी गणाः। सर्वत्र सर्वकार्येषु सर्वकर्मसु सर्वदा। पातु मां देवदेवी च लक्ष्मीः सर्वसमृद्धिदा। इति ते कथितं दिव्यं कवचं सर्वसिद्धये। यत्र तत्र न वक्तव्यं यदीच्छेदात्मनो हितं। सठाय भक्तिहीनाय निन्दकाय महेश्वरी। न्यूनाङ्गे अतिरिक्ताङ्गे दर्शयेन्न कदाचन। नैस्तवं दर्शयेद् दिव्यं सन्दर्श्य शिवः भवेत्। कुलीनाय महोक्षराय दुर्गा भक्तिपराय च। वैष्णवाय विशुद्धाय दद्यात् कवचमुत्तमं। निजशिष्याय शान्ताय धनिने ज्ञानिने तथा। दद्यात् कवचमित्युक्तं सर्वतन्त्रसमन्वितं। विलिख्य कवचं दिव्यं स्वयंभुकुसुमैः शुभैः। स्वशुक्रैः परशुक्रैश्च नानागन्धसमन्वितैः। गोरोचनाकुङ्कुमेन रक्तचन्दकेन वा। सुतिथौ शुभयोगे वा श्रवणायां रवेर्दिने। अश्विन्यां कृत्तिकायां वा फल्गुन्यां वा मघासु च। पूर्वभाद्रपदायोगे स्वात्यां मङ्गलवासरे। विलिखेत् प्रपठेत् स्तोत्रं शुभयोगे सुरालये। आयुष्मत्प्रीतियोगे च ब्रह्मयोगे विशेषतः। इन्द्रयोगे शुभयोगे शुक्रयोगे तथैव च। कौलवे बालवे चैव वणिजेनैव सत्तमः। शून्यागारे श्मशाने वा विजने च विशेषतः। कुमारीं पूजयित्वादौ यजेद्देवीं सनातनीं। मत्स्यमांसैः शाकशूपः पूजयेत् परदेवतां। घृताद्यैः सोपकरणैः पूपसूपैर्विशेषतः। ब्राह्मणान् भोजयित्वादौ प्रीणयेत् परमेश्वरीं। बहुना किमिहोक्तेन कृते त्वेवं दिनत्रयं। तदाधरेन्महारक्षां शङ्करेणाभिभासितं। मारणद्वेषणादीनि लभते नात्र संशयः। स भवेत् पार्वतीपुत्रः सर्वशास्त्रविशारदः। गुरुर्देवो हरः साक्षात्
पत्नी तस्य हरप्रिया अभेदेन भजेद्यस्तु तस्य सिद्धिरदूरतः सर्वदेवमयीं देवीं सर्वमन्त्रमयीं तथा सुभक्त्या पूजयेद्यस्तु स भवेत् कमलाप्रियः रक्तपुष्पैस्तथा गन्धैर्वस्त्रालङ्करणैस्तथा भक्त्या यः पूजयेद्देवीं लभते परमां गतिं नारी वा पुरुषो वापि यः पठेत् कवचं शुभं मन्त्रसिद्धिः कार्यसिद्धिर्लभते नात्र संशयः पठति य इह मर्त्यो नित्यमार्द्रान्तरात्मा जपफलमनुमेयं लप्स्यते यद्विधेयं स भवति पदमुच्चैः सम्पदां पादनम्रः क्षितिपमुकुटलक्ष्मीर्लक्षणानां चिराय। श्री विश्वसारतन्त्रोक्तं लक्ष्मीकवचं सम्पूर्णं।